पंचराज्येषु विधानसभा निर्वाचनमालक्ष्य नामांकन प्रचारकर्मादीनि सवेगं जायमानानि। रक्षामंत्री राजनाथसिंहस्य तेलंगानाराज्ये जनसभाद्वयीयं सम्बोधनं। तेलंगाना मुख्यमंत्री अपि कुर्यात् तत्र जनसभाद्वयमेव। कांग्रेस दलीयाध्यक्षस्य खड़गे इत्यस्य तावत् राजस्थाने जनसभा सम्बोधनम्। सैन्याधिकारिणां पंचदिवसीयं सम्मेलनम् अद्य आरभ्य नवदिल्ल्याम् आयोज्येत। शीर्षस्तरीये अस्मिन् द्विवार्षिक सम्मेलने राष्ट्रियसुरक्षायां प्रौद्योगिकी प्रयोगक्षेत्रम् आलक्ष्य अत्र अनुष्ठिता स्यात् विशेषचर्चा। विदेशमंत्री डॉक्टर एस जयशंकरः वियतनाम विदेशमन्त्रिणा बोई थान सोन इत्येतेन सह भारत वियतनाम संयुक्तायोगसम्बद्धस्य उपवेशनस्य सहाध्यक्षतां कुर्यात्। आर्थिक वाणिज्यिक वैज्ञानिक प्राविधिक सहयोग विषयेषु स्यात् अत्र बलं प्रदीयमानम्। इस्राएल हमास इत्येतयोः मध्ये जायमानं युद्धम् आलक्ष्य संयुक्तराष्ट्रवक्तव्यम्। गाजा क्षेत्रतः 10 लाख संख्याकाः जनाः जाताः विस्थापिताः। संयुक्तराज्यामेरिकीयेन राष्ट्रपतिना जो बाइडेन इत्येतेन विहिता तावत् इस्राएल देशीय प्रधानमन्त्रिणा अथ पैलेस्टाइन प्राधिकरणस्य अध्यक्षेण महमूद अब्बास इत्येतेन सह चर्चा। अन्ताराष्ट्रीय क्रिकेट विश्वचषक प्रतियोगितायाम् ऑस्ट्रेलिया श्रीलंका दलयोः मध्ये महत्वपूर्ण स्पर्धा अद्य। दलद्वयमेव विजयाभीप्सुकम्। तावत् ह्यः क्रीडिते द्वन्द्वे अफगानिस्तानदलेन इंग्लैंड दलं पराजितम्। अभिवादे, अहमस्मै नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृते कृताः वार्ताः। पंचराज्येषु विधानसभा निर्वाचनार्थं सर्वाणि राजनीतिकदलानि प्रचारकार्ये संलग्नानि सन्ति। अस्यां श्रृङ्खलायां रक्षामन्त्री राजनाथसिंहः अद्य निर्वाचनपरकार्यक्रमेषु व्यस्तः भविष्यति। राजनाथसिंहः तेलंगानाराज्यस्य हुजूराबादस्य महेश्वरं निर्वाचनक्षेत्राणां यात्रां करिष्यति। तत्र तेन नैर्वाचनपराः सभाः सम्बोधयिष्यन्ते। तत्रैव बीआरएस दलप्रमुखः तेलंगाना राज्यस्य मुख्यमंत्री के चंद्रशेखर रावः प्रदेशस्य जनगांव इत्यत्र भुवनागिर्यां सार्वजनिकजनसभाः सम्बोधयिष्यति। अपरत्र कांग्रेस दलनेता राहुल गान्धी मिजोरमस्य द्विदिवसीय यात्रायै गमिष्यति। सः प्रदेशे नैर्वाचनपरेषु कार्यक्रमेषु सम्मिलितः भविष्यति। दलस्य कार्यकर्तृभिः सह मेलनमपि असौ कुर्यात्। तत्रैव कांग्रेसदलाध्यक्षः मल्लिकार्जुन खड़गेः पूर्व राजस्थान प्रणालिका परियोजना यात्रायाः शुभारम्भं करिष्यति। सममेव राजस्थानस्य बारा इत्यतः दलस्य आधिकारिक निर्वाचनाभियानस्य आरम्भमपि असौ कुर्यात्। छत्तीसगढ़स्य पूर्व मुख्यमंत्री रमणसिंहः अद्य आगामी निर्वाचन प्रक्रियाम् आलक्ष्य राजनंदगांव इत्यत्र स्वीय नामांकनं प्रपूरयेत्। तत्र रमणसिंहेन सह केन्द्रीय गृहमंत्री अमित शाहः उपस्थितः भवेत्। रमणसिंहस्य नामांकनाय दलेन सज्जताः कृताः सन्ति। राजनंदगांव इत्यस्य स्टेट स्कूल इत्यस्य क्रीडाङ्गणे सामान्य सभा तत्र आयोजयिष्यते, यत्र गृहमन्त्रिणः अमितशाहस्य सम्बोधनमपि भविष्यति। अवधेयास्पदमस्ति यत् छत्तीसगढ़े द्वयोः चरणयोः निर्वाचनं भविष्यति। प्रथमचरणे नवंबर मासस्य 7 दिनाङ्के मतदानं भविष्यति। द्वितीयचरणस्य मतदानं नवंबर मासस्य एव 17 दिनाङ्के अनुष्ठितं स्यात्। 33 करोड़ एलपीजी के उपभोक्ताओं को 200 रुपया प्रति सिलेंडर राहत देने का काम किया गया है। इसका मतलब है अब वो 1100 का सिलेंडर 900 रुपया में बहनों को उपलब्ध रहेगा। ये बड़ी घोषणा शायद आज तक मैंने 200 रुपया की सब्सिडी, इतनी बड़ी सब्सिडी पहली बार देखी है।
बीआरएस इत्येतस्य दलस्य प्रमुखः के चन्द्रशेखर रावः राज्यविधानसभा निर्वाचनार्थं दलस्य निर्वाचनघोषणापत्रं ख्यापितवान्। घोषणापत्रे बीआरएस इत्येतेन दलेन सौभाग्यलक्ष्मी योजनायाः आरम्भं कर्तुम् आश्वासनमपि दत्तम्। यस्मिन् राज्ये अर्हाभ्यः महिलाभ्यः प्रतिमासं 3,000 रूप्यकाणि प्रदास्यन्ते। तत्रैव सामाजिककल्याणवृत्तौ 5,000 रूप्यकाणि, दिव्याङ्गजनेभ्यः च 6,000 रूप्यकाणि प्रतिमासं प्रदातुं घोषणा कृता अस्ति। तत्रैव कांग्रेसदलेन राज्यविधानसभा निर्वाचनार्थं 55 प्रत्याशीनां प्रथमसूची ख्यापिता। अस्यां सूच्यां प्रदेशकांग्रेसदलाध्यक्षः लोकसभा सांसदः रेवंत रेड्डिः, सांसदः उत्तमकुमाररेड्डिः इत्येतयोः नाम सम्मिलितम् अस्ति। मध्यप्रदेशाय 44,100 प्रत्याशीनां, छत्तीसगढ़निमित्तं 63 प्रत्याशीनां सूचिः ख्यापिता। सैन्याधिकारिणां सम्मेलनम् अद्यारभ्य 20 दिनाङ्कं यावत् नवदिल्ल्याम् आयोज्येत। शीर्षस्तरीये अस्मिन् द्विवार्षिकसम्मेलने भारतीयसेनया सम्बद्धेषु नीतिगतनिर्णयेषु विमर्शः क्रियेत। रक्षामन्त्री राजनाथसिंहः अक्टोबर् मासस्य 18 दिनाङ्के सम्मेलने उपस्थितः स्यात्। रक्षाप्रमुखः जनरल अनिल चौहान इत्यसौ, थलसेनाध्यक्षः जनरल मनोज पाण्डेय, वायुसेनाप्रमुखः VR चौधरी इत्येते सम्मेलनं सम्बोधयिष्यन्ति। प्रधान प्रशासनिक वैज्ञानिक परामर्शदः डॉक्टर अजय कुमार सूदः राष्ट्रीय सुरक्षायै प्रौद्योगिक्याः लाभविषये व्याख्यानं करिष्यति। सेनायाः शीर्षनेतृत्वं भारतीयसेनायाः रणनीतिभिः सम्बद्धसज्जतानां समीक्षां समेत्य वर्तमानस्य भविष्यस्य च सुरक्षागतिविधीनां विषये विमर्शं करिष्यति। अत्र विशेषतः तावत् वर्तमानसज्जता, सम्बन्धितपरिवर्तनप्रक्रिया, प्रशिक्षणप्रकरणानि, मानवसंसाधनप्रबन्धादि विभिन्नेषु विषयेषु विचारः अनुष्ठास्यते। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं झटित्येव मिलामः। मैं क्या जी, सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। स्वागतं समेषां वार्ताप्रियाणाम्। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वकीय वियतनाम सिंगापुर यात्राक्रमस्य आद्ये चरणे ह्यः वियतनाम देशस्य राजधानीं हनोई नगरं प्राप्तवान्। तत्रत्येन विदेशमन्त्रिणा बोई थान सोन इत्येतेन भारतीय विदेशमन्त्रिणः पारम्परिकं स्वागतं कृतं। वियतनामदेशं प्राप्य विदेशमन्त्री ऐतिहासिकं ट्रान क्वोक पैगोडा इत्यत्र भ्रमणाय गतवान्। सामाजिकान्तर्जालपटले डॉक्टर एस जयशंकरः अलिखत् यत् ट्रान क्वोक पैगोडा इत्यत्रत्यः बोधिवृक्षः भारत-वियतनामदेशयोः चिरपुरातनसम्बन्धस्य वस्तुतः प्रतीकभूतः इति। सः एतदपि उक्तवान् यत् एष वृक्षः तात्कालिक राष्ट्रपतिना डॉक्टर राजेन्द्रप्रसादेन 1960-1920 वियतनामदेशस्य राष्ट्रपतये हो चि मिन्ह इत्येतस्मै उपायनीकृतः आसीत्। विदेशमन्त्री तावत् अद्य 18 संयुक्तायोगसम्बद्धस्य उपवेशनस्य अपि सः अध्यक्षतां कुर्यात्। विदेशमन्त्री डॉक्टर एस जयशंकरः वियतनाम यात्रावधौ द्विपक्षीय सहयोग संवर्धनम् उद्दिश्य विविधोपायानां विषये चर्चां विधास्यति। ह्यः तावत् विदेशमन्त्री वियतनामदेशस्य बाक्निन् नगरे रवीन्द्रनाथ ठाकुरवर्यस्य प्रतिमायाः अनावरणं कृतवान्। कार्यक्रमं तत्र सम्बोधयन् विदेशमन्त्री वियतनामदेशस्य जनानां मध्ये रवीन्द्रनाथ ठाकुरवर्यीय विषये उत्साहं दर्शं कृतज्ञतां प्रकटितवान्। विदेशमन्त्री प्रवासी भारतीय समुदायमपि तत्र सम्मिलितवान्। इस्राएल हमास इत्येतयोः मध्ये जायमानं युद्धमालक्ष्य संयुक्तराष्ट्रवक्तव्यं। गाजा क्षेत्रतः 10 लाख संख्याकाः जनाः जाताः विस्थापिताः इति। अपरत्र संयुक्तराज्यामेरिकीयेन राष्ट्रपतिना जो बाइडेन इत्येतेन इस्राएलदेशीय प्रधानमन्त्रिणा अथ पैलेस्टाइन प्राधिकरणस्य अध्यक्षेण महमूद अब्बास इत्येतेन सह नागरिकसुरक्षां, मानवसहायतां च आधृत्य चर्चा विहिता। एतन्मध्ये इस्राएलदेशेन गाजाक्षेत्रीयाः जनाः ततः निर्गन्तुं प्रार्थिताः सन्ति। अपरत्र परं हमास इत्येतेन सन्देशमेतं न्यक्कर्तुम् एव जनाः उक्ताः। नेपालदेशे हिन्दू श्रद्धालुभिः दशहरा पर्वणः प्रथमदिवसे पूजार्चनं विहितं। भारतमिव नेपालदेशे अपि नवरात्रपर्व हर्षोल्लासेन आचर्यते। अत्र अपि मातुः दुर्गायाः सश्रद्धं पूजनार्चनं विधीयते।
क्रिकेट क्रीडायाः विश्वचषकप्रतियोगितायाम् अद्य ऑस्ट्रेलिया श्रीलंका दलयोः मध्ये स्पर्धा भविष्यति। एषा स्पर्धा लखनऊस्थे एकाना क्रीडाङ्गणे क्रीडिष्यते। ऑस्ट्रेलिया दलं श्रीलंका दलं च विश्वचषकप्रतियोगितायाम् एतस्यां स्वीयप्रथमजयाय क्रीडिष्यतः। एतेन सह एव वार्तासंस्करणमेतत् सम्पद्यते। पुनरपि वार्ताः आदाय आगमिष्यामः। तावत् शुभं भूयात्।